मोक्षमार्गस्य नेतारं भेत्तारं कर्मभूभृतां ज्ञातारं विश्वतत्त्वानां वन्दे तद्गुणलब्धये। त्रैकाल्यं दर्वषट्कं नवपदसहितं जे षट्काललेस्यः पञ्चान्ये चाष्टिकाया व्रतसमितिगतिज्ञानचारित्रभेदा इत्येतन्मोक्षमूलं तिरुन्महिते प्रोक्तहर्विरिसे प्रत्येति श्रद्धाति स्पृशति च मतिमान् यः स वेशोदृष्टि सिद्धे जयपसिद्धे चौविहारणफलं पत्ते वन्दितारन्ते वोच्छम् आरणाकंसो उज्जणम् निहणं स्नानं च निच्छरणं दंसणानि चरितं त्वानुमाराहणा भणिया। ओम भ्रीम आचार्य उमा स्वामी विरचित तत्त्वाश्रुत अवतर अवतर सम्मुषष्ट्यावायनाम अत्र तिष्ठत अट स्थापना। जय हो जय हो। अत्र मम सन्निहितो भावो संधिकरणम। जय हो जय हो। ओम भ्रीम वापस पहुंचिएगा जल्दी से। ओम भ्रीम आचार्य उमा स्वामी विरचित तत्त्वाश्रुत जन्म जरा मृत्युनाशनाय जलम नृपामति स्वाहा स्वाहा की आवाज करिएगा। ओम ह्रीम आचार्य उमा स्वामी विरचित्वा संसार तामना चंदन पामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी विरचित्वा अक्षय प्राप्ति अक्षतान पामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी विरचित्वा कामर्षणाय पुष्पम पामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी विरचित्वा सुधारुनाशनाय नैवेद्य पामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी विरचित्वा मोहन कामनाशनाय दीपम पामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी विरचित्वा अष्टकम धूपम पामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी तत्वाश्रुतम मोक्ष प्राप्ते फलम नृपामति स्वाहा। ओम ह्रीम आचार्य उमा स्वामी तत्वाश्रुतनाविमन प्राप्ते अर्घ्यम नृपामति स्वाहा। आइए सौधर्म जी पहुंचे मंडल पर। सम्यक दर्शन ज्ञान चरित्राणि मोक्ष मार्ग है तत्वार्थ श्रद्धानम सम्यक दर्शनम तन्निसर्गादधिकमाद्वा जीवा जीवाश्रव बंध संवर निजरा मोक्षास्तत्वम नाम स्थापना द्रव्यभाव तस्तन्यास है प्रमाण नैरधिगम निर्देश स्वामित साधनाधिकरण स्थिति विधानतः सत्संख्या क्षेत्र स्पर्शन कालांतर भावाल बहुत्वेश्च मतिश्रुतादि मनप्रह केवलानि ज्ञानम तत्प्रमाणे आद्य प्रोक्षम प्रत्यक्ष मन्यत मति स्मृति संज्ञा चिंता विनिबोध इत्यनर्थांतरम तदिन्द्रियानिन्द्रिय निमित्तम अवग्रहे हावाय धारणः बहु प्राणि श्रितानुक्त ध्रुवाणां क्षेत्राणाम अर्थस्य व्यंजनस्यावग्रह न चक्षुरनिन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वैनेक द्वादश भेदं भव प्रत्योधिर्देव नारकाणां क्षयोपशम निमित्तः षड्विकल्पः शेषाणां ऋजु विपुलमति मनः पर्ययः विशुद्ध्य प्रतिपाताभ्यां तद्विशेषः विशुद्धि क्षेत्रस्वामी विषेभ्यो अधि मनः पर्ययो मति श्रुत्योर्निबंधो द्रव्ये सस्वप्रायेषु रूपे स्ववधे तदनंत भागे मनः पर्यस्य सर्वदर्पर्यायेषु केवलस्य एकादिनी भाज्यानि युगपदिकस्मिन्ना चतुर्भ्यः मति श्रुतावधयो विपर्यश्च स दशतो रविशेषादिरिच्छोपलब्धेरुन्मत्वत् नैगम संग्रह व्यवहार रजु सूत्र शब्द समविरूढ़ेवं भूतानया इति तत्वार्थाधिगमे मोक्षशास्त्रे प्रथमोऽध्याय। नमो नमः। उदक चंदन तंदल पुष्प कैश्चरु सुदीप शदूफल अर्घ कै धवल मंगल गानी रवा कुले जिन गई जिन सूत्र मामी जी। ओम ह्रीम आचार्य उमा स्वामी विरचित तत्वार श्रुति प्रथम अध्याय नर्क पद प्राप्ताय अर्घ्यम नृपांति स्वाहा। औपशमिकक्षायिको भावो मिश्रश्च जीवस्य सततमौरैक पारिणामिकौ च दीनवाष्टादशैकविंशतित्रिभेदा यथाक्रमं सम्यक्त्व चारित्रे ज्ञान दर्शन दान लाभ भोगो भोग वीर्याणि च ज्ञान ज्ञान दर्शन लब्ध्यश्चतुस्त्रि पंचभेदः सम्यक्त्व चारित्र संयम संयमाश्च गति कसाय लिंग मिथ्या दर्शन ज्ञान संहिता सिद्ध लेस्यास चतुश्चतुस्त्रय कै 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 षड्भेदः जीव भव्या भव्यत्वानि च उपयोगो लक्षणं स द्विविधोश्च चतुर्भेद संसारिणो मुक्ताश्च स मनस्का मनस्कः संसारिणस्त्रसस्थावरः पृथिव्यप्तेजो वायु वनस्पतयः स्थावरः दीन्द्रियादयस्त्रसः पंचेन्द्रियाणि द्विविधानि निर्वृत्त्युपकरणे द्रविन्द्रियं लब्ध्युपयोगौ भावेन्द्रियं। स्पर्शन रसन घ्राण चक्षु श्रोत्राणि स्पर्श रस गंध वर्ण शब्दास्तदर्थाः श्रुत मनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमि पिपीलिका भ्रमर मनुष्यादीनामेकैक वृद्धानि संजिनः समनस्कः विग्रह गतो कर्मयोगः अनुश्रेणी गतिः अविग्रहा जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः एक समया विग्रह एकम द्यौ त्रीन वानाहारकः समूर्छन गर्भोपादा जन्म सचित सित समृतः क्षेत्रा मिश्राश्चकसस्तद्योनयः जरायुज्यांडज पोतानां गर्भः देवनारकाणामुत्पादः शेषाणां समूर्छनम् औदारिक वैक्रिकाहारक तेजस कारणानि शरीराणि परम परम सूक्ष्मं प्रदेशतो संख्ये गुणं प्राक् तेजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदिकस्मिन्ना चतुर्भ्य निरुपभोग मंत्यम गर्भ समूर्छनज माध्यम औपादिकं वैक्रियिकं लब्धि प्रत्ययं च तेजस्मपि शुभं विशुद्धमव्याघाति चाहारकं परमत संयतस्येव नारक समूर्छिनो नपुंसकानि न देवः शेषास्त्रिवेदः औपाधिक चरणोत्तम देह संख्ये वर्षायुषो न पुवर्त्यायुषः इति तत्वार्थाधिक में मोक्षशास्त्र द्वितीय अध्याय। नमो नमः। उदक चंदन तंदुल पुष्प कई शरु दीप सदु फल अर्घ कई धवल मंगल गानी रवाकुले जिन ग्रही जिन सूत्र मामी अजय। इसके बाद वो कुबेरन तैयार है। ओम ब्रीम आचार्य उमा स्वामी विरचित तत्वार शुद्ध द्वितीय अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नृपामति स्वाहा। रत्न शर्करा बालुका पंक धूम तमो महातमः प्रभा भूम्यो घनाम्बु वाताकाश प्रतिष्ठाः सप्ताधोदः तासु त्रिंशत् पंचविंशति पंचदश दशत्रि पंचोनेक नरक शतसहस्राणि पंचचैव यथाक्रमं नारका नित्या सुवतर लेस्या परिणाम देह वेदना विक्रियः परस्परोदिरित दुःखः संकलिष्टा सुरोदिरित दुःखाश्च प्राक् चतुर्थ्या ते स्वेकत्रि सप्तदश सप्तदशद्वाविंशति त्रयस्त्रिंशत् सागरोपमा सत्त्वानां परा स्थितिः जम्बूद्वीप लवनोदादयः शुभनामानो द्वीप समुद्रः द्विर्द्विर्विष्कम्भः पूर्व पूर्व परिक्षेपिनो वल्या कृत्यः तन्मध्ये मेरु नाभिर्वृत्तो योजन सत सहस्र विष्कम्भो जम्बूद्वीपः भरत हेमवत हरि विधे रम्यक हैरण्यवतेरावत वर्षः क्षेत्राणि तद्विभाजिन पूर्वापरायता हिमवन महाहिमवन निषद नील रुक्मी शिखरिणो वर्षधर प्रवर्तः हेमार्जुन तपनीय वैडुर रजत हेमयः मणि विचित्र पार्श्वा उपरि मूले च तुल्य विस्तारः पद्म महापद्म तिगिंश केसरी महापुंडरीक पुंडरीका हृदास्तेषामुपरि प्रथमो योजन सहस्रायामस्तदर्थ विस्कम्भो हृदय 10 योजनावगः तन्मध्ये योजनं पुष्करं तद्द्विगुण हृदय पुष्कराणि च तन्निवासिन्यो देव्यः श्री हिरी धृति कीर्ति बुद्धि लक्ष्म्यः पल्योपमस्थितयः स सामानिक परिषत्कः गंगा सिंधु रोहित रोहितास्या हरिधरिकांता सीता सीतोदा नारी नरकांता सुवर्ण रूप्यकुला रक्ता रक्तोदः सरितस्तन्मध्यगः दयोर्दयोः पूर्वाः पूर्वगः शेषास्त्वपर्गः 14 नदी सहस्र परिवृता गंगा सिंधवाद्यो नद्यः भरत 26 पंच योजन सत्विष्टारः 624 भागा योजनस्य तद्दिगुण द्विगुणा विस्तारा वर्षतर वर्षा विदेहान्तः उत्तरा दक्षिण तुल्यः भरैतीरावतयोर्वृद्धिह्रासौ ससम्याभ्यामुत्सर्पिण्यवसर्पिणीभ्यां ताभ्यामप्रा भूम्यो स्थितः एकद्वित्रिपल्योपमस्थितयो हेमवतक हारिवर्षक देवकुर्वकः तथोत्रः विदेहेषु संख्ये कालः भरतस्विस्कम्भो जम्बूद्वीपस्य 90 दीर्घातकी खंडे पुष्करार्धे च प्रांग मानुषोत्रान् मनुष्यः आर्या मलेच्छाश्च भरे तेरावत विदेहा कर्म भूमियोन्यत्र देव कुरुत्तर कुरुभ्य निरिस्थिति परावरे त्रिपल्योपमांतर मुहूर्ते त्रियग योनिजानां च इति तत्वार्थाधिक में मोक्षशास्त्रे तृतीयोऽध्याय। नमो नमः। उदक चंदन तंदुल पुष्प कई चरु सुदीप सदूफल अर्घ कई धवल मंगल गानि रवाकुले जिन ग्रही जिन सूत्र मामी जे। ओम ब्रह्माचार्य उमा स्वामी विरचित तत्वार शुद्ध तृतीय अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नृपांति स्वाहा। देवाश्चतुर्निकायः आदितस्त्रिषु पितान्तलेस्यः दशाष्ट पञ्चद्वादश विकल्पः कल्पोपन पर्यन्तः इंद्र सामानिक त्रायष्टेन्स पारिषदात्मवृक्ष लोकपालानिक प्रकीर्णिकाभियोग्य किल विशिकाश्चैकसः त्रायष्टेन्स लोकपाल वर्ज्या व्यंतर ज्योतिष्कः पूर्वयोर्द्विन्द्रः काय प्रविचारा आ एशानात् शेषः स्पर्श रूप शब्द मनः प्रविचारः परे प्रविचारः भवनवासिनो सूर्णाग विद्युत सुपर्णाग्नि वातस्तनितो दधि दीप दिक् कुमारः वेंत्रः किन्नर किम पुरुष महोरग गंधर्व यक्ष राक्षस भूत पिशाचः ज्योतिष्कः सूर्या चंद्रमसौ ग्रह नक्षत्र प्रकीर्णक तारकाश्च मेरु प्रदक्षिणा नित्य गतयो निरीलोके तत्कृतः काल विभाग बहिरवस्थितः वैमानिकः कल्पोपन्ना कल्पातीताश्च उपरि उपरि सौधर्मीशान सनत कुमार महेंद्र बर्म ब्रह्मोत्तर लांतो कापिष्ट शुक्र महाशुक्र सतार सहसा रेश्वानत प्राणतयो राणाच्युतयोर नवसु ग्रहेकेषु विजय वैजय जयंता पराजितेषु सर्वार्थ सिद्धौ च स्थिति प्रभा सुखदितिलेस्या विशुद्ध विषयतोधिकः गति शरीर परिग्रहाभिमानतो हीनः पीत पद्म शुक्लेस्या द्वित्रिशेषेषु प्राग्रेविकेभ्य कल्पः ब्रह्मलोकालया लोकांतिकः सारस्वतादित्य वहर्निरुर्ण गर्दतोय तुषिताभ्या बाधारिष्टाश्च विजयादिषु द्विचर्मः औपादिक मनुष्यभ्य शेषास्त्र यज्ञोनः स्थिति रसूर्णाग सुपर्ण दीप शेषानाम सागरोपम त्रिपल्योपमार्धहीनमितः सौधर्म ईशान्यो सागरोपमे अधिके सानत कुमार महेंद्रियो सप्त त्रिसप्त नवैकादश त्रयोदश पंचदश विरधिकानि तु आर्नाच्युत्यादूर्ध्वमेकके नौसु ग्रहेकेषु विजयादिषु सर्वासिद्धौ च अप्रापल्योपम अधिकं परतः परतः पूर्वा पूर्वानान्तरा नारकाणां च द्वितीयादिषु दशसहस्राणि प्रथमायां भवनेषु च वेन्द्राणां च परापल्योपम अधिकं ज्योतिष्काणां च तदष्टभागोपरा लोकान्तिकानामष्टो सागरोपमानि सर्वेषाम् इति तत्वार्थाधिगमे मोक्षशास्त्रे चतुर्थोऽध्याय। नमो नमः। इसके बाद तैयार रहें ईशानेन्द्र। उदक चंदन तंदुल पुष्प कई चरु सुदीप सदु फल अर्घ कई धवल मंगल गानि रवाकुले जिन ग्रही जिन सूत्र महमियजे। ओम ब्रह्माचार्य उमा स्वामी विरचित तत्वार शुद्ध चतुर्थ अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नृपांति स्वाहा। अजीव काया धर्मा धर्मा कास पुर्गला द्रव्यानि जीवाश्च नित्यावस्थितान रूपाणि रूपिणा पुर्गला आकाशा देक द्रव्यानि निष्क्रियाणि च असंख्या प्रदेशा धर्मा धर्मिक जीवाना आकाशस्यानन्तः संख्या संख्याश्च पुर्गलानां नाणुः लोकाकाशे वगा धर्मा धर्म कृत्स्ने एक प्रदेशादिषु भाज्य पुर्गलानाम् असंख्य भागादिषु जीवानां प्रदेशनहार विसर्पाभ्यां प्रदीपोद् गतिस्थित उपग्रहो धर्मा धर्मरूपकारः आकाशस्य वगः शरीरवाङ्मनः प्राणापानः पुर्गलानां सुख दुःख जीवित मरणोपग्रहश्च परस्परोपग्रहो जीवानां वर्तना परिणाम क्रिया प्रत्ता प्रत्यय च कालस्य स्पर्श रस गंध वर्ण वंत पुद्गलः शब्द बंध सौक्ष्म शौल संसान भेद तमस्या तपोदोत्वन्तश्च अणुः स्कंधाश्च भेद संघातेभ्य उत्पद्यन्ते भेदादनु भेद संघाताभ्यां चाक्षुष सद्द्रवलक्षणम् उत्पाद वै द्रवयुक्तं सत् तद्भावयं नित्यार्पिता नर्पि सिद्धे स्नेहृक्ष्वाद् वंद न जगन्य गुणानां गुण साम्य सदृशानां द्वयाधिकादि गुणानां तु बंधे दिगो परिणामिको च गुण प्रयव द्रव्यं कालश्च सोनंत समय द्रव्याश्रया निर्गुणा गुणाः तद्भाव परिणाम इति तत्वार्थादि में मोक्षशास्त्रे पंचमोऽध्याय। नमो नमः। चंदन तंदुल पुष्प कई चर सुदीप सदु फल अर्घ कई धवल मंगल गानि रवाकुले जिन ग्रहे जिन सूत्र महमियजे। ओम ब्रह्माचार्य स्वामी विरचित तत्वार शुद्ध पंचम अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नृपांति स्वाहा। काय वांग कर्म योग स आश्रव सुह पुण्यस्य सुह पापस्य स कसाय कसायो सांप्रायि क्रियापथयो इंद्रिय कसाय व्रत क्रिया पंचचतु पंच पंच विंशति संख्या पूर्वस्य भेदा। तीव्र मंदज्ञताज्याभावाधिकरण वीर विशेषेभ्यस्तद्विशेष अधिकरणं जीवा जीवः आद्यं संभ्रम संभारं वारं योग कृत कारितानुमत कषाय विशेषै चतुश्चैकसः निवर्तना निक्षेप संयोग निसर्गा द्वि चतुर्द्वि त्रिभेदापरम तत्प्रदोष नीनो माश्रयांतराय सानो घाता ज्ञान दर्शनावर्णयो दुख शोक तापाक्रंदन वध परिदेव नान्यात प्रोभयस्थानान यसद्विदस्य भूतभ्रत्न कंपादान सराक्षयादि योग शांति शौचमिति सद्विदस्य केवली श्रुत संग धर्म देवा वर्णवादो दर्शन मोहस्य कसायो दयात्रि परिणामश्चारित्र मोहस्य बहुवारं परिघृत्तं नारकस्य युष मायातेर्यज्ञोनस्य अल्पारं परिघृत्तं मानुषस्य सभा मार्दवं च निशीलव्रतत्वं च सर्वेषां सराग संयम समय काम निर्जरा बाल तपांसि देविश्च सम्यक्त्वं च योगकृता विषमात्मं चाशुभस्य नाम्न तद्विपरीतं शुभस्य दर्शन विशुद्धिर्विनय संपन्नता शीलव्रते स्वनति चारोचिन ज्ञानोपयोग संवेगो शक्ति तष्ट्याग तपसी साधु समाधिर्वैयावृत्करण महदाचार बहुसुत प्रवचन भक्ति रावश्यका परिहानिर्मार्ग प्रभावना प्रवचन वत्सलत मिति तीर्थकरतस्य परात निंदा प्रशंसे सद सद गुणोच्छारणोर्भावने च नीचैर्गोत्रस्य तद्विप्रयो नीचैर्वृत्तिनुसेको चौत्रस्य विघ्नकरण मंत्रायस्य इति तत्वार्थाधिगमे मोक्षशास्त्रे षष्ठोऽध्याय नमो नमः। इसके बाद तैयार रहे सनत इंद्र। उदक चंदन तंदुल पुष्प कई चर सुदीप सधूफल अर्घ कई धवल मंगल गानि रवाकुले जिन ग्रहे जिन सूत्र महमियजे। ओम ह्रीमाचार्य उमा स्वामी विरचित तत्वार शुद्धि षष्ठम अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नृपांति स्वाहा। हिंसा नितष्टया ब्रह्म परिग्रह हेभ्यो विरति व्रतम देश सर्वतोनु महति तत्स्थैर्यार्थं भावना पंच पंच वांग मनुगुप्तिर्यादा निक्षेपण समित्या लोकितपान भोजनानि पंच क्रोध लोभ हृत्व हास्य प्रत्याख्यानानि नीची भाषणं च पंच शून्यागार विमोचितावास परोपरोधाकरण भैक्ष शुद्धि सधर्मा विसंवादः पंच इष्टिराग कथाश्रवण तन मनोहरांग निरीक्षण पूर्वरतानुस्मरण 20 रस सौसरी संस्कार त्यागा पंच मनोज्ञ मनोजिंद्रिय विषय रागद्य सृजनानि पंच हिंसा दिस्विहा मुद्रा पाया वत दर्शनम दुखमेवा मैत्री प्रमोद कारुण्य माध्यष्ट्यानि च सद्गुणादि क्लिश मानविनेषु जगत का स्वभाव संवेक विराग्यार्थम परमत योगात् प्राण व्यय प्रोपणम हिंसा असर विधान मनितम रत्तादान श्रेयम मैथुन म ब्रह्म मूर्छा परिग्रह निशल्योव्रति अगारि नगारश्च अनुव्रतोगारि दिग्देशानर्थदन विरति स्वायिक प्रोसरोप वासो भोग परिभोग परिमाणातिथि संविभाग व्रत संपन्नस्य मारणान्तिकीं सलेखनां जोषिता शंका कांक्षा विचिकित्सानि दृष्टि प्रशंसा संस्वा सम्यक दृष्टि रतिचारः ब्रस्लेषु पंच पंच यथाक्रमं बंधवदच्छदाति भारारोपणं पान निरोधा मिथ्योपदेश रहो व्याख्यान कूटलेख क्रिया न्यासापहार साकार मंत्रभेदा स्तेन प्रयोग तथा हितादान विरुद्ध राज्यातिक्रम हिनादिक मानुमान प्रतिरूपक व्यवहारा परविवाह कर्णेत्रिका परिगृहीता परिगृहीता गमनानंग कीड़ा काम तीव्रा विनिवेशा क्षेत्रवास्तु हिरण्य स्वर्ण धन्य धान्य दासी दास कुप्य प्रमाणातिकर्म ऊर्ध्वाधस्त्रियक व्यतिकरण क्षेत्रवृद्धि स्मृति यंत्राधानानि आनयन प्रेस प्रयोग शब्द रूपानुपात पुगलक्षेपः कंदर्प कौतकुच मौखरिया संख्याति कर्णो भोग परिभोग नर्तक्यानि योग दुख प्रणिधानानाद स्मृतनुपस्थानानि अप्रत्यवेक्षिता प्रमाजितो सर्गादान संसरोपक क्रमणानाद्र स्मृतनुपस्थानानि सचित संबंध समिश्रावि स्वदुपक्वाहारा सचित निक्षेपापिधान परव्य देश माश्री कलातिकर्म जीवित मरणाशंसा मित्रानुराग सुखानुबंध निदानानि अनुग्रहार्थम स्वस्याति सर्गो दानम विधिक द्रव्यदात्री पात्र विशेषा तद विशेष इति तत्वार्थाधिक में मोक्ष शास्त्रे सप्तमोध्याय नमो नमः। उदक के चंदन सनत इंद्र जी लेना। सनातन को, सनातन कौन है? आप है क्या? वो कौन से इंद्र है? सनत इंद्र जी सुरेंद्र कुमार जी बरकोटी वाले अर्घ समर्पण करेंगे। उन्होंने शांति धारा की थी। संतोष कुमार जी बरिया घाट वाले हैं वो। इनके बाद आप अर्घ समर्पण करना। हाथ लगा लो, कोई बात नहीं, आ गया तो हाथ लगा ले। उदक चंदन तंदुल पुष्प कई चर सुदीप सदूफल अर्घ कई धवल मंगल गानि रवाकुले जिन गहे जिन सूत्र महम जे। ओम ब्रह्माचार्य उमा स्वामी विरचित तत्वार श्रुति सप्तम अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नपामति स्वाहा। मिथ्या दर्शन विरति प्रमाद कसाय योगाबंध हेतु है स कसायत्व जीव कर्मणो योग्यान पुरगला दत्ते स बंध है प्रकृति स्थित अनुभव प्रदेशा तद विधेय आद्यो ज्ञान दर्शनवरन वेदनीय मोहिनी आयु नाम गोत्रांतराय पंच नव दष्टा विंशति चतुर्दि चत्वारिंशत् द्वि पंच वेदा यथाक्रमं मतिश्रुतादि मन प्रय केवलानां। चक्षुर चक्षुरोधि केलानां निद्रा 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 प्रचला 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 इष्ट्यान गृध्यश्च स दशद्विद्ये दर्शन चारित्र मोहन्या कसाय कसाय वेद्याख्यास 3 2 9 16 वेदा सम्यक्त मिथ्या तु भयान कसाय कसायो हास रत्यरति शोक भय जुगुप्सा स्त्री पुण्य पुंसक वेदानंतानुवंद्य प्रत्याख्यान प्रत्याख्यान संजन विकल्पाश्चैकस क्रोध मान माया लोभा नारक तैर्यज्ञोन्मानस दैवानी गति जाति शरीरांगोपांग निर्माण बंधन संघा संसान सहनन स्पर्श रस गंध वर्णानुपूर्व्या गुरु लघु घाता प्रघाता तपोदोच्च उच्छ्वास विद्यायो गत्य प्रत्येक शरीर तरह सुभग सुस्वर शुभ सूक्ष्म प्राप्ति श्रेयादि यशा कीर्ति चित्राणि तीर्थ करोत्तम च उच्चैर्निचैश्च दान लाभ भोगोग वीर्याणाम आदितस्तिश्रीणा मंत्रायस्य च 30 सागरूपम कोटि कोटयः परा स्थिति सप्ततिर्मोहन्यस्य विंशतिर्नाम गोत्रयोः 33 सागरोपमान्यायुष अपरा द्वादश मुहूर्ता वेद्यस्य नाम गोत्रयोरष्टो शेषाणाम अंतर्मुहूर्ता विपाकोऽनुभव स यथानाम ततश्च निर्जरा नाम प्रत्ययः सर्वतो योग विशेषात् सुखमेक्षेत्रावगः सीता सर्वात्म प्रदेशे सुनंतानंत प्रदेशा सद्वेद सुभायुर्नाम गोत्राणि पुण्यम अतो नियत पापम इति तत्वार्थादिगमे मोक्षशास्त्रे अष्टमोऽध्याय। नमो नमः। उदक चंदन तंदुल पुष्प कई शरु सुदीप सदु फल अर्घ कई धवल मंगल गान रवा कुले जिन गई जर सूत्र महामिया जी। ओम ब्रह्माचार्यो स्वामी विरचित तत्वार सूत्रे अष्टम अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नवामति। आश्रो निरोध संवर स गुप्ति समिति धर्मानुपेक्षा परिसज चारित्रे तपसा निर्जरा च सम्यक योग निग्रहो गुप्ति इर्याभाषेषणादान निक्षेपो सर्गा समितः उत्तम क्षमार्दो अर्ज शौच सत्य संयम तपस्या किंचन्य ब्रह्मचर्यानि धर्म अनित्य शरण संसारिकत्व न्यत्व शुच्याश्र संवर निजरा लोक बोधि दुर्लभ धर्मस्वाख्या तत्वानुचिंतन मनुप्रेक्षा मार्गाच निर्जार्थम परिषोडभ्या परिसहा क्षुत्पिपासा शीतोषण समसक नाग्न्यारतिश्री चर्यानि सत्या सय्याक्रो सुवद याचना लाभ रोग तीर्ण स्पर्श मल सत्कार पुरस्कार प्रज्ञा ज्ञान दर्शनानि सुख सांप्राय छद्मष्ट वितरागयोश्चतुर्दश एकादश जिने बादर सांप्राय सर्वे ज्ञानावर्णे प्रज्ञा ज्ञाने दर्शन मोहांत्रयो दर्शना लाभो चारित्र मोहे नागन्या रतिश्री सत्या क्रोश याचना सत्कार पुरस्कार वेदनीय शेषः एकादयो भाज्या युग पदे कस्मिन्ने को न विंशते सामायिक छेदोपस्थापना परिहार विशुद्धि सुख सांप्राय यथाख्यान मीति चारित्रम अंसनाव मौदरी वृत्ति परिसंख्यान रस प्रीत्या वियुक्त सय्यासन काय क्लेशा बाह्यम तप प्रायश्चित विनय वैयावृत्त स्वाध्याय विसर्ग ध्यानांतरम न चतुरस पंचद्दी वेदा यथाक्रमं प्राग ध्यानात् आलोचना प्रतिक्रमण तदुभय विवेक विसर्ग तपस्या परिहारोपस्थापना ज्ञान दर्शन चारित्रोपचार आचार्योपाध्याय तपस्वी शैष्लान गण कुल संघ साधु मनुज्ञानाम वाचना प्रेक्षानुप्रेक्षामनाय धर्मोपदेशा बाह्यवंत्रोपद्यो उत्तम सहन से एकाग्र चिंता निरोधो ध्यान मांतर मुहूर्तात् आर्थ रौद धर्म शुक्लानि परिमोक्ष हेतु आर्थ म मनोगस्य संप्रयोगे तद विप्रयोगाय स्मृति समन्वाहार विपरीतम मनोगस्य वेदनायाश्च निदानं च तद्विरत देश विरत परम संयतानां हिंसा नितष्टे विषय संरक्षणभ्यो रौद म विरत देश वर्तयो आज्ञापाय विपाक संस्थान विच्याय धर्म्यम शुक्ले चाद्ये पूर्वविदः परे केवलिनः पृथक तैकत्व वितर्क सूक्ष्म क्रिया प्रतिपाते व्युपरत क्रिया निवर्तिनी त्रेक योग काय योगा योगानाम एकाश्रय स वितर्क विचारे पूर्वे अविचारम द्वितीयम वितर्क श्रुतम विचारोर्थ व्यंजन योग संक्रांति सम्यक दृष्टि श्रावक वृत्तानंद वियोजक दर्शन मोहक सबकोपसम कोप शांत मोहक सबका क्षीण मोजना क्रमशो संख्ये गुण निजराह पुला कुकुश कुशिल निर्ग्रंथ स्नातका निर्ग्रंथ संयम श्रुत प्रतिसेवना तीर्थ लिंग लेशोपार स्थान विकल्पतः साध्य इति तत्वार्थादि में मोक्षशास्त्रे नवमोऽध्याय। नमो नमः। इसके बाद तैयार रहे महेंद्र। उदक चंदन तंदुल पुष्प कई चरु सुदीप सदु फल अर्घ कई धवल मंगल गानि रवा कुले जिन ग्रही जिन सूत्र महमयजे। ओम ह्रीं आचार्य उमा स्वामी विरचित तत्वार शुद्ध नवम अध्याय अनर्घ पद प्राप्ताय अर्घ्यम नृपांति स्वाहा। आइए महेंद्र नेमीचंद जी जैन फोटो वाले। मोहक ज्ञान दर्शनांतर साक्ष्य केवलम बंध हेतुभा निर्जराभ्याम कृत्स्न कर्म विप्रमोक्षो मोक्ष औपशमिकादि भव्यत्वानां च अन्यत्र केवल सम्यक्त ज्ञान दर्शन सिद्धितेभ्य तदनंतर मूर्ध्वं गच्छत्या लोकांतात् पूर्व प्रयोगात असंगत्वाद बंधच्छता तथा गति परिणामाच आविद्य कुलाल चक्रवत वैपगत लेपालांबु उदयरंड बीज वदग्नि शिखावच धर्माश्री काया भावात क्षेत्र काल गति लिंग तीर्थ चारित प्रत्येक बुद्ध बोधि ज्ञानावगाहनांतर संख्याल्प बहुतत साध्य इति तत्वार्थाधिक में मोक्षशास्त्रे 10वां नमो नमः। इसके बाद शांतधारा करता परिवार उदक चंदन तंदुल पुष्प कई चरु सुदीप सदु फल अर्घ कई धवल मंगल गान रवा कुले जिन ग्रही जिन सूत्र महमियजे। ओम ब्रह्माचार्य उमा स्वामी विरचित तत्वार शुद्ध समाध्याय अनर्घ पद प्राप्त है अर्घ्यम नपामति स्वाहा। आइए शांतधारा करता परिवार दोनों। अक्षर मात्र पदशरहीनम व्यंजन संधि विवर्जित रेफम साधु विरत्रे मम छवितव्यम को न विमोयते शास्त्र समुद्रे दशाध्याये परिच्छिन्ने तत्वार्थे पठिते सति फलं स्यादुपवासस्य भासितं मुनिपुङ्गवे तत्त्वार्थसूत्रकर्तारं गृद्धपृच्छोपलक्षितं वन्दे गणेन्द्र सञ्जातम् उमा स्वामी मुनीश्वरं जं सकैतं कीरै जं च न सकैतः सत्तणं सत्यमाणो जीवो पावै अजरमरं ठाणं तयर्णं वैधर्णं संयम शरणं च जीदयाकरणं अन्त समाय मरणं चौगै दुःखं निवारयि। कोटिशतं द्वादशैव कोट्यो लक्षानि शीतिस्तरिकानि चैव 50 अष्टोषसहस्रसङ्ख्या मेतच्युतं पञ्चपदं नमामि। अरिहन्त भासित्यर्थं गणहर देवी गन्ध्यं सम्मं प्रणमामि भक्तिजुतो सुदनाणमहो वहिं शिरसा गुरुवः पान्तु नो नित्यं ज्ञान दर्शन नायिका चारित्राणा गंभीरा मोक्ष मार्गोपदेशिका। उदक चंदन तंदुल पुष्पिके चरु सुदीप सुधूप फलार्घ के धवल मंगल गान रवा कुले जिन ग्रहिन सूत्र महम यजे। ओम ह्रीं आचार्य उमा स्वामी विरचित तत्वाश्रुतनामो संपूर्ण महा अर्घ्यम निरूपामिति स्वाहा। शांति शांति धाराः पुष्पांजलिं क्षिपामि। जिनवाणी के ज्ञान ते सूझे लोकालोक सोवाणी मस्तक नमो सदा देत हो धोक। हे जिनवाणी भारती तोय जपो दिन रैन जो तेरो शरणा गए सो पावे सुख चैन। देव भज मरहंत को गुरु सेवा निर्गंध दया धर्म पालो सदा यही मोक्ष का पंथ। सब मंत्रों में श्रेष्ठ है महामंत्रम का, इसीलिए सब मिले जपो मंत्र महानव का। 9 बार।